कुंभे पुनर्वसौ जातम् केरले चोलपट्टने कौस्तुभांशं धराधीशं कुलशेखरमाश्रये घुष्यते यस्य नगरे रंगयात्रा दिने दिने तमहं शिरसा वंदे राजानं कुलशेखरम् श्रीमदृढव्रतनृपोऽयमुपेत्य पुत्रम् श्रीरामचन्द्रमिव दिग्रथराजराजः मान्यो बभूव कुलशेखरनामधेयम् श्रीवंशमौलिचरणौ शरणं प्रपद्ये यो हर्निशं भगवतश्चरणारविन्द भृङ्गाङ्घ्रिसेवनसुधाशनसुप्रमत्तः श्रीरङ्गनाथमपि नास्मरदेष्टदेवम् श्रीवंशमौलिचरणौ शरणं प्रपद्ये श्रुत्वैव यो जनकजां कुणपेन नीताम् हन्तुं निशाचरपतिं प्रियता प्रमत्तः श्रीराघवं पथि ददर्श प्रियानुजाभ्यां श्रीवंशमौलिचरणौ शरणं प्रपद्ये आज्ञापिताद् भगवता पृथनाधिनाथात् संस्कार पञ्चकमवाप्य स कौस्तुभांशः श्रीराघवाङ्घ्रिवनजं शरणं प्रपेदे श्रीवंशमौलिचरणौ शरणं प्रपद्ये ज्वालावलौ प्रपतनं सुहृदोऽनिल संसारि संसदि वरासनतोऽतिरम्यम् मत्वा गृहात् प्रव्रजितो वनमाजगाम श्रीवंशमौलिचरणौ शरणं प्रपद्ये प्राप्ते जवन्दितपदे जसुतात्मजत्वं रामायणाह्वयमितोऽनुचरोऽस्य यज्ञे वेदस्तमाश्रयदसौ भगवत्पदाप्त्यै श्रीवंशमौलिचरणौ शरणं प्रपद्ये यो ब्राह्मणब्जरविरामपथैकपान्थः गावो धनानि सुबहूनि ददौ द्विजेभ्यः चक्रे स्तुतिं भगवतोऽथ मुकुन्दमालां श्रीवंशमौलिचरणौ शरणं प्रपद्ये दातुं फलान्यभिमतानि समुत्सुकोऽपि श्रीराघवो भगवदीयपदाब्जसेवां येनार्थितोऽपि वसुधासुरपादपेन श्रीवंशमौलिचरणौ शरणं प्रपद्ये आबाल्यमेव भगवत्पदपङ्कजार्चां
नीलांशजां निजसुतां भगवत्सुकामां दत्त्वार्थितो भगवतश्वशुरो बभूव श्रीवंशमौलिचरणौ शरणं प्रपद्ये रामश्चतुर्दशसहस्रमहंसरक्षो दण्डत्रयेण भगवानिति संनिशम्य यो दात्कथां कथयते निखिलाङ्गभूषाः श्रीवंशमौलिचरणौ शरणं प्रपद्ये आराधिता नृपतिनाखिलदेव्यदेशाः मेनेधिका भगवतोऽपि तदीयदासाः रङ्गङ्गपातसुलभो भगवानलाभे श्रीवंशमौलिचरणौ शरणं प्रपद्ये।